सभी को नमस्कार। UP assistant professor screening test 2020, इसको हम देखते हैं। उदीर्ण रोग प्रतिरोधकं जनैः अभीक्ष्णमक्षुण्णतयातिदुर्गम् उपेयुषो मोक्षपथं मनस्विनः त्वमग्रभूमिर्निरपाय संश्रया। निरपाय संश्रया इत्यस्य पदस्य को अर्थः? पुनरावृत्तिरहितः संश्रयः यस्याः सा। पररूप संधेः उदाहरणं प्रयुज्यते। अभावप्रत्ययम् आलम्बते निद्रावृत्ति। ब्रह्मणा विज्ञापितेन आचार्य भरतेन नाट्यप्रयोगे का वृत्तिर्योजिता कैशिकी। माथुराः पाटलिपुत्रकेभ्यः आढ्यतराः। पंचमी विभक्तेः का उदाहरण। तर्कभाषायां प्रकरणसमहेत्वाभासस्य का अपरा संज्ञा? सत्प्रतिपक्षः। कठोपनिषदनुसारम् अव्यक्तात् परः कः? पुरुषः। अव्यक्त से परे पुरुष। समभिव्याहारः किं वाक्यम्? सा काष्ठा सा परा गतिः परम पुरुषस्य कृते। तस्य निश्चल निस्पन्दा विशिनी पत्रे राजते बलाका निर्मल मरकत भाजन परिस्थिता शंख सूक्तिरिव। व्यंग्यार्थस्य व्यंजकत्वस्य। अलब्धाः लंग लकारस्य मध्यम पुरुष एकवचन। मम्मटानुसारं कयोः दोषयोः निराकरणेन अपारुष्यरूपं सौकुमार्यम् औज्ज्वल्यरूपा कान्तिश्च स्वीकृता? कष्टत्व ग्राम्यत्वयोः। ब्राह्मण सर्वस्व हलायुध का। तर्क भाषानुसारेण न समीचीनं वाक्यमस्ति। गुणगुणिनोः समानकालीनं जन्म, ये समीचीन नहीं है। ये भी सही है, ये भी सही है और ये भी सही है। तन्तवः पटस्य समवायि कारणम्, अयुतसिद्धयोः सम्बन्धः समवायः, तन्तु संयोगः पटस्य असमवायि कारणम्, ये तीनों सही है। एधेय इति पदं हि एध धातोः रूपमस्ति। लिंग लकारस्य उत्तम पुरुष एकवचनस्य। एधेत एधेताम् एधेरन् एधेथा एधेयाथाम् एधेत्वम् एधेय उत्तम पुरुष। किमत्र चित्रं यदि विशाखे शशाङ्कलेखामनुवर्तेते इति इयमुक्तिरस्ति दुष्यन्तस्य। दुष्यन्त की। पाली भाषायाः उत्पत्ति विषये पर्याय पलियाय पालियाय पाली एवं रूपेण विकास यात्रा अभवत् इति इदं कस्य आचार्यस्य मतम्? तो भिक्षु जगदीश काश्यपस्य। वेदांत सारमतेन तुरीयं किमुच्यते? अनुपहितं चैतन्यम्। महाभाष्यानुसारं यो वा इमां पदसः स्वरसः अक्षरसश्च वाचं विदधाति स को भवति? आर्त्विजीनः। गड्डलिकाप्रवाहेण एव एषां भेद इत्यभिधानमसत्। मम्मटेन पंक्तिरियं कुत्र उद्घाटिता? गुणालङ्कारयोः भेदनिरूपणप्रसङ्गे। ऋक्प्रातिशाख्यानुसारं को नामी स्वरः नास्ति? तो ई ए ओ ये नामी स्वर है, अ नहीं है। वेदान्तसारमतेन कारणशरीरव्यष्ट्युपहितं चैतन्यम् उच्यते प्राज्ञ इति। आलाने गृह्यते हस्ती वाजी वल्गासु गृह्यते। हृदये गृह्यते नारी यदिदं नास्ति गम्यताम्। कस्मिन् रूपके? मृच्छकटिके। शुनःशेपाख्यानं कस्मिन् ब्राह्मणे वर्तते? ऐतरेय ब्राह्मणे। योगदर्शनानुसारं कति चित्तविक्षेपाः? 9। अनर्थका हि मन्त्राः। कौत्सः। कादम्बरीकथामुखवर्णनानुसारं राज्ञः शूद्रकस्य समीपं कः खलु सुभटोरःकपाटविघटितकवचसहस्रान्धकारमध्यवर्तिनि करिकरटगलितमदजलासारदुर्दिनास्वभिसारिकेव समरनिशासु असकृत् आजगाम। अनेक बार आई। सकृत मतलब एक बार, असकृत मतलब अनेक बार आई। कौन आई? राजलक्ष्मी। शूद्रक राजा के पास अनेक बार लक्ष्मी आई, राजलक्ष्मी। गोपस्य स्त्री गोपी, यहाँ पर कौन सा सूत्र लगेगा? पुंयोगादाख्यायाम इति ङीष्। वाच्य व्यंग्ययोः प्राधान्य विवक्षायाः कारणं भवति चारुतोत्कर्ष निबंधनम्। प्रियसर्पिष्कः पदे समासोऽस्ति बहुव्रीहिः। बत सखि कियदेतत् पश्य वैरं स्मरस्य प्रियविरहकृशेऽस्मिन् रागिलोके तथा हि उपवनसहकारोद्भासि भृङ्गच्छलेन प्रतिविशिखमनेनोट्टङ्कितं कालकूटम्। उपमेयं पदम, यहाँ पर उपमेय पद क्या है? तो उपवन सहकारोद्भासी भृंगाः, ये उपमेय पद है। वेदानुसारं केन मंत्रेण अभिमंत्रिताः आपः वज्रीभूता भवन्ति? तो गायत्र्याभिमंत्रिताः। यस्य च शब्दस्य श्रवणादेव संबन्धः प्रतीयते सा श्रुति का विनियोक्त्री। नित्यसमासो नाम यत्र भवति अश्वपद विग्रहः। ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदोऽध्ययो गेयश्च इति कस्य प्रयोजनस्य दृष्टान्त एषः? आगम प्रयोजनस्य। वेदांत सारानुसारं साधन चतुष्टये नास्ति ईश्वर प्रणिधानम। नित्यानित्य विवेक वस्तु ये भी है, मोक्षत्व भी है, इहा मूत्र फल भोग विरागः ये भी है, और षट संपत्ति एक और ईश्वर प्रणिधान नहीं है। नंदने यहाँ पर प्रत्यय है ल्यू। दश रूप का अनुसारम प्रस्तुत संबंधी भिन्नार्थम सहसोदितम किम कथ्यते? गंडः। छन्नोपान्तः परिणत फल द्योतिभिर्काननाम्रैः त्वय्यारूढे शिखरमचलः स्निग्धवेणी सवर्णे नूनं यास्यत्यमर मिथुन प्रेक्षणीयामवस्थां मध्ये श्यामस्तन इव भुवः शेषविस्तारपाण्डुः इति कस्य पर्वतः वर्णितः? आम्रकूटः। गगनारविन्दं सुरभि अरविन्दत्वात् सरोजारविन्दवत् इत्यस्मिन् अनुमाने प्रयुक्तो हेतु आश्रय सिद्ध। ओदनं भुञ्जानो विषं भुङ्क्ते तथा युक्तं चानीप्सितम्। रत्नावली नाटिकायाः प्रथमाङ्कस्य नाम किं? मदन महोत्सवः। वेदान्तसारे अनुभववाक्यमस्ति, अनुभववाक्यमिति उद्धृतं महावाक्यमस्ति अहं ब्रह्मास्मि। लौकिकसंस्कृतस्य रामैः इत्यस्य पदस्य स्थाने वैदिकसंस्कृते किं रूपं भवति? रामेभिः। सर्षिजम् इत्यत्र कः प्रत्ययः? डः। तत्त्वार्थसूत्रम् उमास्वातेः। न मृत्युरासीदमृतं न तर्हि न रात्र्याह्ना नासीत् प्रकेतः। प्रकेतः का अर्थ क्या है? प्रज्ञानम्। पुरोगामिनः समीकरणस्य उदाहरणम् अवधारयत। समीकरण का उदाहरण विष्णुः। दृशः पृथुतरीकृता जित निजाब्जपत्रत्विषः चतुर्भिरपि साधु साध्विति मुरसैः समं व्याहृतं शिरांसि चलितानि विस्मयवशाद्ध्रुवं वेधसा विधाय ललनां जगत्त्रयललामभूतामिमां। कस्य यमुक्ति? राज्ञः। शुष्कः यहाँ पर प्रत्ययता। मेघदूते त्रिभुवन गुरोः पुण्यं धाम कस्याः नद्याः मरुद्भिः धूतोद्यानं? गंधवत्याः। मेघदूत में जो त्रिभुवन गुरु पुण्य धाम किस नदी का वर्णन है? तो गंधवती। दुर्लभ गुणा विभवाश्च अपेयेषु तडागेषु बहुतर मोदकं भवति इति यमुक्तिरस्ति वसन्तसेनायाः। सायं सवन कर्मसु जगति छन्दोयुक्तं तारं स्वरम् उत्पादयन् प्राणवायुः कुत्र भ्रमण कुर्वति? शिरसि भ्रमण वर्तते। नियम विधेः उदाहरणम् अस्ति व्रीहीन् अवहन्ति। यवनानि इत्यत्र कस्मिन् अर्थे ङीष् प्रत्ययम् इत्ययं प्रत्ययः प्रयुक्तोऽस्ति? लिप्यर्थे। मनसा आत्मगत सुखादौ गृह्यमाणे कः सन्निकर्षः? संयुक्तसमवायः। मम्मटानुसारेण लक्षणायाः उदाहरणं नास्ति गौरनुबन्ध्यः। अदृष्टम् अप्यर्थम् अदृष्टवैभवात् करोति सूक्तिर्जनदर्शनात् अतिथिम्। सूक्तिरियं कस्य ग्रन्थस्य? नैषधमहाकाव्यस्य। नीलोत्पलम यहाँ नपुंसकत्व के इससे होता है तो परवल लिंगम द्वंद्व तत्पुरुषयोः। सांख्य सिद्धांतोऽस्ति सतः सत् जायते। उपसर्गम् इत्यत्र टच् प्रत्ययः अव्ययीभावे शरत् प्रभृतिभ्यः। यशस्करः ट प्रत्ययः। वेदान्तसारे इन्द्रो मायाभि पुरुरूप इयत श्रुतिरियं कस्मिन् प्रसंगे उद्धृता? व्यष्ट्यभिप्रायेण अज्ञानस्य अनेकत्व प्रसंगे। भाषोत्पत्ति प्रसंगे समन्वय सिद्धान्तस्य प्रवर्तकः हेनरी स्वीट। चक्रम् इत्यस्मिन् उदाहरणे कस्मिन् अर्थे विद्यमानस्य सह अव्ययस्य समासो जातः? यौगपद्यार्थे। सांख्यकारिकानुसारेण अविशेष संज्ञा अस्ति तन्मात्राणाम् अविशेष संज्ञा। शतपथ ब्राह्मणोक्त्याः प्रदीप्ततर आहवनीय अग्निः कस्य रूपं? वरुणस्य। दशतयी ऋग्वेद को दशतयी कहते हैं। सत्कार्यवादेः उत्पत्तेः पूर्वं कार्यं कीदृशम्? अव्यक्त रूपेण सत्। अव्यक्त रूप से सत्य होता है कार्य। पहले उत्पत्ति से पहले कार्य अव्यक्त रूप से सत होता है। को वैदिको देवः चित्रस्रवस्तमः? वरुण। पूरोत्पीडे तडाकस्य परिवाहः प्रतिक्रिया। सूक्तिरियं उत्तररामचरिते कस्मिन् अंके? तृतीय अंके। भक्त भगत प्रसाद प्रसाद कर्म करम प्रचार प्रचार और धर्म धर्म इत्येते शब्दाः उदाहरणानि सन्ति आगमस्य। अपोहवाद बौद्धदर्शनस्य। योऽसावसौ पुरुषः सोऽहमस्मि, ये कहाँ का है? तो ईशावास्योपनिषद। किमपि किमपि मंदम मंदमासक्तियोगादविरलित कपोलं जल्पतोरक्रमेण अशिथिलपरिरम्भव्यापृतैकैकदोष्णोः अविदितगतयामा रात्रिरेव व्यरंसीत्। अशिथिलपरिरम्भव्यापृतैकैकदोष्णोः पदमिदं कस्य बोधकम्? सीतारामयोः। तत्त्वमसि महावाक्यम् अखण्डार्थं बोधयति जहत् अजहत् लक्षणया। अल्पाच्तरम् इसका उदाहरण शिवकेशवौ। अग्निहोत्रं जुहोति उत्पत्तिविधेः उदाहरणम्। उपसर्गाणां स्वातन्त्र्येण सार्थकत्वं गार्ग्यस्य। नाट्यमण्डपस्य कौ द्वौ द्वारपालरूपेण स्थितौ? नियति मृत्युश्च। शब्दो नित्यः कृतकत्वात् आत्मवत्, अत्र कृतकत्वात् विरुद्धो हेत्वाभासः। विरुद्धो हेत्वाभासः। हन्तायं पृथ्वीमिमां विदधानीह वेह वा इत्यत्र प्रयुक्तो वा निपातः कस्मिन् अर्थे प्रयोग वैशिष्ट्यं दधाति? विचारणार्थे। किं कथनम् असत्यम्? शुद्धचैतन्यमेव आत्मा इति भाट्टः, ये असत्य है। स्थूल शरीरमात्मा इति चार्वाक सही है। बुद्धिरात्मा इति बौद्ध सही है। अज्ञानम आत्मा इति प्रभाकर तार्किक, ये भी सही है, ये असत्य है। प्रमाण समुच्चयस्य लेखकोऽस्ति दिङ्नागः। गुरुजन परतन्त्रतया दूरतरं देशमुद्यतो गन्तुम् अलिकुलकोकिल ललिते नयिष्यति सखी सूरिव समयेऽसौ। काक्वाक्षिप्त वक्रोक्तेः, ये उदाहरण किसका है? काक्वाक्षिप्त वक्रोक्तेः। नाट्यशास्त्रानुसारं नाट्यम् उद्विग्न चेतसां कृते कीदृशं भवति? धृतिः। प्रीति अप्रीति विषादात्मकाः प्रकाशप्रवृत्ति नियमार्थाः सन्ति गुणाः। प्रीति सत्वगुण का, फिर रजोगुण और विषाद तमोगुण का। प्रकाश सत्वगुण, प्रवृत्ति रजोगुण और नियम तमोगुण। महामहानीलशीला रुचः पुरो निषेदिवान् कंसकृशासविष्टरे श्रितोदयाद्रेरभिसायमुच्चकैः अचूचुरच्चन्द्रमसो अभिरामताम्। यहाँ चंद्रमसो अभिरामताम को अचूचुरत, चंद्रमा की कांति को किसने चुरा लिया? तो नारद ने। भगवन दंभोलिघटितेयं रसना या दारुण दानवो दंतोदीर्णैः न दीर्यते लौहसारमयं हृदयं यत् संस्मृत्य यावनान् परसहस्रान् दुराचारान् शतधा न भिद्यते भस्मसाच्च न भवति। कस्य इदं कथनं? ब्रह्मचारी गुरोः। शिवराज विजय में ब्रह्मचारी के गुरु कहते हैं उस योगी को कि हे भगवान, ये जो दानवों का अति अत्याचार है, इससे ये हृदय विदीर्ण नहीं होता, उनकी जो यातनाएं उनको सुनकर और दुराचार सुनकर। 100 टुकड़े नहीं हो जाते, ये भस्मसात क्यों नहीं हो जाता? ये कहते हैं ब्रह्मचारी के गुरु। असत्य कथनमस्ति। विवृत आभ्यंतर प्रयत्न सही है, विवाह बाह्य प्रयत्न सही, ईषद विवृत आभ्यंतर प्रयत्न सही, संवृत भी आभ्यंतर प्रयत्न है, ये हो गया गलत। तो इस प्रकार से ये हुआ UP assistant professor 2020 screening test Sanskrit. जयतु संस्कृतम, जयतु भारतम।